इति सुवहागः लोकः सुवर्गम् सुवर्गमेव सुवर्गमिति सुवहागम् एवास्मै अस्मै लोकम् लोकम् प्ररोचयति रोचयत्युजुम् ऋजुमा आघारयति घारयत्युजुः ऋजुरिव इव हि प्राणः प्राणः सन्ततम् प्राण इति प्राणः सन्ततमा सन्ततमिति सन्ततम् आघारयति घारयति प्राणानामन्नाद्यस्य प्राणानामिति प्राणानाम् अन्नाद्यस्य सन्तत्यै अन्नाद्यस्येत्यन्न अद्यस्य सन्तत्या अथो सन्तत्या इति सन्तत्यै अथो रक्षसाम् अथो इत्यथो रक्षसामपहत्यै अपहत्यैयम् अपहत्या इत्यपहत्यै यम् कामयेत कामयेत प्रमायुकः प्रमायुकः स्यात् प्रमायुक इति प्रमायुकः स्यादिति इति जिह्मन् जिह्मन् तस्या आघारयेत् घारयेत् प्राणम् प्राणमेव प्राणमिति प्राणम् एवास्मात् अस्माज्जिह्मम् जिह्मन्नयति नयति ताजक् ताजक् प्रमीयते मीयते शिरः शिरो वै वा एतत् एतद्यज्ञस्य यज्ञस्य यत् यदाघारः आघार आत्मा आघार इत्याघारः आत्मा ध्रुवा ध्रुवाघारम् आघारमाघार्य आघारमित्याघारम् आघार्य ध्रुवाम् आघार्येत्याघार्य ध्रुवागुंसम् समनक्ति अनक्त्यात्मन् आत्मन्नेव एव यज्ञस्य यज्ञस्य शिरः शिरः प्रति दधाति दधात्यग्निः अग्निर्देवानाम् देवानाम् दूतः दूत आसीत् आसीद्दैव्यः दैव्योऽसुराणाम् असुराणाम् तौ प्रजापतिम् प्रश्न्यम् प्रजापतिमिति प्रजापतिम् प्रश्नमैताम् ऐतागुंसः स प्रजापतिः प्रजापतिर्ब्राह्मणम् प्रजापतिरिति प्रजापतिः ब्राह्मणमब्रवीत् अब्रवीदेतत् विब्रूहि ब्रूहीति इत्या आश्रावय श्रावयेति इदम् देवाः शृणुतेति इति तदब्रवीत् अब्रवीदग्निः अग्निर्देवः देवो होता होतेति इति यः य एव देवानाम्
तम् तमवृणीत अवृणीत ततः ततो देवाः देवा अभवन् परासुराः असुरा यस्यैवम् एवम् विदुषः प्रवरम् प्रवृणते प्रवरमिति प्रवृणते भवति प्रवृणत इति प्रवृणते भवत्यात्मना परास्य अस्य भ्रातृव्यो भवति ब्राह्मणश्च चाब्राह्मणः अब्राह्मणश्च च प्रश्नमेयाताम् ब्राह्मणाय इयाताम् ब्रूयाद्यत् अध्याहात्मने अध्याहेत्यधि आत्मनेधि ब्राह्मणम् पराहात्मानम् पराहेति आत्मानम् पराः तस्मात् ब्राह्मणो न परोक्ष्य इति परा उच्यः आयुष्ये आयुर्दा अग्ने आयुर्दा इत्यायुः दाः अग्न आप्यायस्व सन्ते तेव अवते ते हेड उत्तममित्युत्तमम् प्रणः नो देव्या आनः नो दिवः दिवोऽग्नाविष्णु अग्नाविष्णु अग्नाविष्णु इमम् अग्नाविष्णु इत्यग्नाविष्णु इमम् मे वरुण त्वायामि याम्युत् चित्रमिति चित्रम् अपान्नपात् नपादा आहि ह्यस्थात् उपस्थम् जिह्मानाम् उपस्थमित्युपस्थम् जिह्मानामूर्ध्वः ऊर्ध्वो विद्युतम् वसानः विद्युतमिति विद्युतम् वसान इति वसानः तस्य ज्येष्ठम् महिमानम् हिरण्यवर्णाः परि हिरण्यवर्णा इति हिरण्यवर्णाः परियन्ति यह्वीरिति यह्वीः समन्याः अन्यायन्ति उपयन्ति यन्त्यन्याः अन्याः समानमूर्वम् नद्यः पृणन्ति
पृणन्तीति पृणन्ति तमो ऊशुचिम् शुचिगुं शुचयः शुचयो दीदिवागुंसम् दीदिवागुंसमपाम् अपान्नपातम् नपातम् परितस्थुः तस्थुरापः आप इत्यापः तमस्मेराः अस्मेरायुवतयः युवतयो युवानम् मर्मृज्यमानाः परियन्ति यन्त्यापः आप इत्यापः शुक्रेण शिक्वना रेवदग्निः अग्निर्दीदाय निध्मः अनिध्मो घृतनिर्णिगप्सु घृतनिर्णिगिति घृतनिर्णिक् अप्स्विद्यप्सु इन्द्रावरुणयोः अहगुं सम्राजो रवः सम्राजोरिति सम्राजोः अव आवृणे वृण इति वृणे तानः नो मृडातः मृडात ईदृशे इतीदृशे इन्द्रावरुणायुवम् इन्द्रावरुणेतीन्द्रावरुणा युवमध्वराय अध्वराय नः नो विशे जनाय महि शर्म यच्छतमिति यच्छतम् दीर्घप्रयज्युमिति दीर्घप्रयज्युम् अतियः यो वनुष्यति वयम् जयेम पृतनासु दूढ्यः दूढ्य इति दूढ्यः आनः नो मित्रावरुणेति मित्रावरुणा प्रबाहवा बाहवेति बाहवा त्वन्नः नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वा यासि श्रेष्ठा इति यासि श्रेष्ठाः यजुष्ठो वह्नितमः शोषुचानः वह्नितम इति वह्नितमः शोषुचानो विश्वाद्वेषागुंसि मुमुग्ध्यस्मदित्यस्मत् सत्वम् त्वन्नः नो अग्ने वमः अवमो भवोती ऊती नेदिष्ठो अस्या उषसो व्युष्टा इति उष्टौ यक्ष्मणः नो वरुणगुं रराणो वीहि मृडीकगुं सुहवो नः सुहव इति सुहवः न एधी प्रप्रेति अयमग्निः भरतस्य शृण्वे वियत् यत्सूर्यो न रोचते
रोचते बृहत् बृहद्भाः भा इति भाः अभियः यः पूरुम् पूरुम् पृतनासु पृतनासु तस्थौ तस्थौ दीदाय दीदाय दैव्यः दैव्यो अतिथिः अतिथिः शिवः शिवो नः न इति नः प्रते ते यक्षि यक्षि प्रते त इयर्मि इयर्मि मन्म मन्म भुवः भुवो यथा यथा वन्द्यः वन्द्यो नः नो हवेषु हवेष्विति हवेषु धन्वन्निव इव प्रपा प्रपा असि प्रपेति प्रपा असि त्वम् त्वमग्ने अग्न इयक्षवे इयक्षवे पूरवे पूरवे प्रत्न प्रत्नराजन् राजन्निति राजन् विपाजसा पाजसा विज्योतिषा ज्योतिषेति ज्योतिषा सत्वम् त्वमग्ने अग्ने प्रतीकेन प्रतीकेन प्रत्योष ओषयातु धान्यः यातु धान्य इति यातु धान्यः वृक्षयेषु दीद्यत् वृक्षयेष्वित्युरुक्षयेषु दीद्यदिति दीद्यत् तगुम् सुप्रतीकम् सुप्रतीकगुम् सुदृशम् सुप्रतीकमिति सुप्रतीकम् सुदृशग्स्वञ्चम् सुदृशमिति सुदृशम् स्वञ्चमविद्वागुंसः अविद्वागुंसो विदुष्टरम् विदुष्टरगुंसपेम विदुष्टरमिति विदुः तरम् सपेमेति सपेम स यक्षत् यक्षद्विश्वा विश्वा वयुनानि वयुनानि विद्वान् विद्वान् प्रहव्यम् हव्यमग्निः अग्निरमृतेषु अमृतेषु वोचत् वोचदिति वोचत् अगुंहोमुचे विवेश अगुंहोमुच इत्यगुंहः मुचे विवेशयत् यन्मा मा विनः न इन्द्र इन्द्रेन्द्र इन्द्रक्षत्रम् क्षत्रमिन्द्रियाणि इन्द्रियाणि शतक्रतो शतक्रतो नो शतक्रतो इति शतक्रतो अनुते ते दायी दायीति दायी समिधो यजति समिध इति समिधः यजति वसन्तम् वसन्तमेव एवर्तूनाम् ऋतूनामव अवरुन्धे रुन्धे तनो न पातम् तनो न पातं यजति तनो न पातमिति तनो न पातम् यजति ग्रीष्मम् ग्रीष्ममेव एवाव अवरुन्धे रुन्धे इडः इडो यजति यजति वर्षाः वर्षा एव एवाव अवरुन्धे रुन्धे बर्हिः बर्हिर्यजति यजति शरदम् शरदमेव एवाव अवरुन्धे रुन्धे स्वाहाकारम् स्वाहाकारं यजति स्वाहाकारमिति स्वाहाकारम् यजति हेमन्तम् हेमन्तमेव एवाव अवरुन्धे रुन्धे तस्मात् तस्मात् स्वाहा
स्वाहाकृताः स्वाहाकृता हेमन् स्वाहाकृता इति स्वाहाकृताः हेमन् पशवः पशवो वा अवसीदन्ति सीदन्ति समिधः समिधो यजति समिध इति समिधः यजत्युषसः उषस एव देवतानामव अवरुन्धे रुन्धे तनो न पातं यजति तनो न पातमिति तनो न पातं यजति यज्ञमेव एवाव अवरुन्धे रुन्ध इडः इडो यजति पशूनेव एवाव अवरुन्धे रुन्धे परिहिर्यजति प्रजामेव प्रजामिति प्रजाम् एवाव अवरुन्धे रुन्धे समानयत उपभृतः समानयत इति आनयते उपभृतस्तेजः उपभृत इत्युपभृतः तेजो वै वा आज्यं प्रजाः प्रजा बर्हिः प्रजा इति प्रजाः बर्हिः प्रजासु प्रजास्वेव प्रजास्विति प्रजासु एव तेजः तेजो दधाति स्वाहाकारं यजति स्वाहाकारमिति स्वाहाकारं यजति वाचमेव एवाव अवरुन्धे रुन्धे दशसं सम्पद्यन्ते दशाक्षरा विराट् दशाक्षरेति दश अक्षराः विराडन्नं विराडिति विराट् अन्नं विराट् विराजा विराडिति विराट् विराजैव विराजेति विराजा अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धे रुन्धे समिधो यजति समिध इति समिधः यजत्यस्मिन्नेव लोके प्रतिष्ठति तनो न पातं यजति तनो न पातमिति तनो न पातं यजति यज्ञ एवान्तरिक्षे प्रतिष्ठति तिष्ठतीडः इडो यजति पशुष्वेव प्रतिष्ठति बर्हिर्यजति एव देवयानाः पन्थानः देवयाना इति देवयानाः पन्थानस्तेषु तेष्वेव प्रतिष्ठति स्वाहाकारं यजति स्वाहाकारमिति स्वाहाकारं यजति सुवर्ग एव सुवर्ग इति सुवहागे एव
लोके प्रतिष्ठति तिष्ठत्येतावन्तः एतावन्तो वै देवलोकाः देवलोकास्तेषु देवलोका इति देवलोकाः तेष्वेव यथा पूर्वम् प्रति यथा पूर्वमिति यथा पूर्वम् प्रतिष्ठति तिष्ठति देवासुराः देवासुरा येषु देवासुरा इति देवासुराः येषु लोकेषु लोकेष्वस्पर्धन्त अस्पर्धन्त ते देवाः प्रयाजैरेभ्यः प्रयाजैरिति प्रयाजैः येभ्यो लोकेभ्यो असुरान् प्राणुदन्त अनुदन्त तत्प्रयाजानाम् प्रयाजानामिति प्रयाजत्वं यस्य प्रयाजत्वमिति प्रयाजत्वम् यस्यैवम् विदुषः प्रयाजाः प्रयाजा इज्यन्ते प्रयाजा इति प्रयाजाः इज्यन्ते प्रैभ्यः एभ्यो लोकेभ्यः भ्रातृव्यान्नुदते अभिक्रामम् जुहोति अभिक्राममित्यभिक्रामम् जुहोत्यभिजित्यै यः अभिजित्या इत्यभिजित्यै यो वै प्रयाजानाम् मिथुनमिति प्रयाजानाम् मिथुनम् वेद प्रजया पशुभिः प्रजयेति प्रजया पशुभिर्मिथुनैः पशुभिरिति पशुभिः मिथुनैर्जायते समिधो बह्वीः समिध इति समिधः बह्वीरिव यजति तनोनपातमिति तनोनपातम् एकमिव मिथुनम् तदिडः इडो बर्हिः बह्वीरिव इव यजति बर्हिरेकम् एकमिव इव मिथुनम् एतद्वै प्रयाजानाम् मिथुनम् प्रयाजानामिति प्रयाजानाम् मिथुनं यः य एवम् वेद प्रजया पशुभिः प्रजयेति प्रजया पशुभिर्मिथुनैः पशुभिरिति पशुभिः मिथुनैर्जायते देवानाम् वै वा अनिष्टा देवता आसन्नथ अथासुराः असुरा यज्ञमजिघागुंसन्ते ते देवाः
देवा गायत्रीम् गायत्रीम् व्योहन् औहन् पञ्चाक्षराणि अक्षराणि प्राचीनानि त्रीणि प्रतीचीनानि ततः ततो वर्म यज्ञाय अभवद्वर्म यजमानाय प्रयाजानुयाजा इज्यन्ते प्रयाजानुयाजा इति प्रयाजा अनुयाजाः इज्यन्ते वर्मैव एव तद्यज्ञाय क्रियते वर्म यजमानाय भ्रातृव्याभिभूत्यै तस्मात् भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै तस्माद्वरूथम् पुरस्ताद्वर्षीयः पश्चाद्रसीयः रसीयो देवा वै पुरा रक्षोभ्य इति रक्षःभ्यः इति स्वाहाकारेण प्रयाजेषु स्वाहाकारेणेति स्वाहाकारेण प्रयाजेषु यज्ञम् प्रयाजेष्विति प्रयाजेषु यज्ञगौ सद्गस्थाप्यमपश्यन् सद्गस्थाप्यमिति संस्थाप्यम् अपश्यन्तम् स्वाहाकारेण प्रयाजेषु स्वाहाकारेणेति स्वाहाकारेण प्रयाजेषु प्रयाजेष्विति प्रयाजेषु समस्थापयन् वै वा एतद्यज्ञम् छिन्दन्ति यत् स्वाहाकारेण प्रयाजेषु स्वाहाकारेणेति स्वाहाकारेण प्रयाजेषु सद्गस्थापयन्ति प्रयाजेष्विति प्रयाजेषु सर्गस्थापयन्ति प्रयाजान् सर्गस्थापयन्तीति संस्थापयन्ति प्रयाजानिष्ट्वा प्रयाजानिति प्रयाजान् इष्ट्वा हवीगुंषि अभिघारयति यज्ञस्य सन्तत्या सन्तत्या इति सन्तत्यै अथो हविः इत्यथो हविरेव एवाकः अकरथो अथो यथा पूर्वम् अथो इत्यथो यथा पूर्वमिति यथा पूर्वम् उपैति एति पिता वै प्रयाजाः प्रयाजा इति प्रयाजाः प्रयानुयाजाः प्रचेति प्रजा अनुयाजा इत्यनुयाजाः
यत्प्रयाजान् प्रयाजानिष्ट्वा प्रयाजानिति प्रयाजान् इष्ट्वा हवीगुंषि हवीगष्यभिघारयति अभिघारयति पिता अभिघारयतीत्यभिघारयति पितैव एव तत्पुत्रेण पुत्रेण साधारणं कुरुते तस्मादाहुः आहुर्यः यश्च चैवम् एवं वेद वेदयः यश्च च न कथा पुत्रस्य केवलं कथा साधारणं पितुरिति इत्यस्कन्नम् अस्कन्नमेव एव तद्यत् प्रयाजेष्विष्टेषु प्रयाजेष्विति प्रयाजेषु इष्टेषु स्कन्दति गायत्र्येव तेन गर्भं धत्ते सा प्रजां पशून् प्रजामिति पशून् यजमानाय प्रजनयति जनयति चक्षुषी वै चक्षुषी इति चक्षुषी वा एते यज्ञस्य आज्यभागौ यत् आज्यभागावित्याज्यभागौ आज्यभागौ यजति आज्यभागावित्याज्यभागौ यजति चक्षुषी एव चक्षुषी इति चक्षुषी एव तद्यज्ञस्य प्रति दधाति पूर्वार्धे जुहोति पूर्वार्ध इति पूर्वार्धे जुहोति तस्मात् पूर्वार्धे चक्षुषी पूर्वार्ध इति पूर्वार्धे चक्षुषी प्रबाहुके चक्षुषी इति चक्षुषी प्रबाहुज्जुहोति प्रबाहुगिति प्रबाहुके जुहोति तस्मात् प्रबाहुके प्रबाहुचक्षुषी प्रबाहुगिति प्रबाहुके चक्षुषी देवलोकम् चक्षुषी इति चक्षुषी देवलोकम् वै देवलोकमिति देवलोकम् वा अग्निना यजमानो नो अनुपश्यति पितृलोकम् सोमेन पितृलोकमिति पितृलोकम् सोमेनोत्तरार्धे ज्ञये उत्तरार्ध इत्युत्तरार्धे अग्नये जुहोति दक्षिणार्धे सोमाय दक्षिणार्ध इति दक्षिणार्धे सोमायैवम् एवमिव
इव हि हीमौ इमौ लोकौ लोकावनयोः अनयोर्लोकयोः लोकयोरनुख्यात्यै अनुख्यात्यै राजानौ अनुख्यात्या इत्यनुख्यात्यैः राजानौ वै वा एतौ एतौ देवतानां यत् उपहोदाः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमागमिष्ठाः स्वधाभिर्यज्ञम् प्रयतञ्जुषन्ताम् ये अग्निदग्धा येनग्निदग्धाः ये मुल्लोकम् पितरः क्षियन्ति यागश्च विद्मयागुम् उचन प्रविद्म मघासु यज्ञगुम् सुकृतञ्जुषन्ताम् श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ।